अभिवाद्ये अहमस्मि विभाविष्टः तत्र भवतां भतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः प्रधानमन्त्रिणा नरेन्द्रमोदिना समेषां छात्राणाम् अभिक्षमता परीक्षणाय डिजिटल इण्डिया सर्वशिक्षाभियान कार्यक्रमयो भूयोऽपि सामञ्जस्यार्थं च बलं प्रदत्तम् असौ दिल्ल्याम् एकस्मिन् उच्चस्तरीय उपवेशने सर्वशिक्षाभियानस्य प्रगतिसमीक्षणावधौ प्राभाषत यत् देशे प्रत्येकं विद्यालयः स्वीय लक्ष्यं विनिर्धारयेत् यस्य प्राप्तिः अस्य शताब्दस्य द्वाविंशतिवर्षं यावत् नूनं भवेत् तेन स्वच्छभारताभियान भिन्नविद्यालयेषु मध्ये स्वच्छविद्यालयप्रतिस्पर्धां समायोजयितुम् अपि परामृष्टम् दिल्ल्याः अन्यतमेन न्यायालयेन दिल्ल्याः प्राक्तन विधिमन्त्रिणः जितेन्द्रसिंहः तोमरस्य प्रतिभूतियाचिका निराकृता अस्ति तोमरः मुधा योग्यतापाधिप्रकरणे समाक्षिप्तोऽस्ति अन्वीक्षणप्रसङ्गे दिल्ल्यारक्षिबलेन असौ प्राक् उत्तरप्रदेशं बिहारं च नीतोऽस्ति अस्य मासस्य नवम दिनाङ्के निग्रहणानन्तरं तोमरः आरक्षिनिग्रहणे अवर्तत विश्वयोगदिवससम्बन्धेषु विभिन्नकार्यक्रमेषु सहभागित्वार्थं विदेशमन्त्री सुषमा स्वराजः सम्प्रति अमेरिकादेशे वर्तते तत्रासौ संयुक्तराष्ट्रमुख्यालये एकस्मिन् योगकार्यक्रमे सहभागित्वम् आवहत् अनन्तरम् असौ न्यूयॉर्कस्थं गणेशमन्दिरमपि अर्चनायै गतवती तत्र समायोजिते एकस्मिन् कार्यक्रमे श्रीमती स्वराजः प्रावोचत् यत् योगः मानवानां स्वास्थ्याय परं हितकारी विद्यते असौ अवादीत् यत् अमेरिकादेशे चत्वारिंश लक्षाधिक द्विकोटिजनाः प्रतिदिनं योगाभ्यासं कुर्वन्ति साम्प्रतं च तावत् काश्चन द्रुतवार्ताः तालिबानीयोग्रवादिभिः भीषण विस्फोट गोलिका वर्षण पुरस्सरम् अफगानिस्तान संसत् समाक्रान्ता द्विहोरात्मकेऽस्मिन् संघर्षे सर्वेऽपि सप्तातंकवादिनो व्यापादिताः सर्वोच्च न्यायालयेन उत्तरप्रदेशस्य शाहजहांपुर जनपदे पत्रकारस्य जगेन्द्र सिंहस्य तथोक्त हत्या प्रकरणस्य अन्वीक्षणं केन्द्रीयान्वीक्षणाभिकरणेन विधापयितुं प्रस्तुतां जनहित याचिकामेकाम् अभिलक्ष्य केन्द्र राज्य शासनाभ्यां प्रेस काउंसिल इति परिषदे च प्रपत्रमेकं प्रेषितमस्ति कैलास मानसरोवर यात्रार्थं प्रस्थितः भारतीय श्रद्धालूनां प्रथमो गुल्मः नाथुला मार्गेण तिब्बतं प्रविष्टः चीनदेशीयाधिकारिभिः श्रद्धालूनां हार्दं स्वागतं विहितम् समग्रस्वास्थ्याय दिल्ल्यां समायोजितं द्विदिवसीयम् अन्ताराष्ट्रिय योग सम्मेलनं ह्यः सुसम्पन्नम् समापन समारोहं सम्बोधयन् गृहमन्त्री न्यगादीत् यत् योगः विभाजनस्य न अपि तु संयोजनस्य कार्यं करोति सम्मेलने देशविदेशेभ्यः समागताः योगगुरवः विशेषज्ञाश्च सहभागित्वमावहन् नवदिल्ल्याः तालकटोरा प्राङ्गणे द्विदिवसीयं राष्ट्रिय योग शिक्षक सम्मेलनं समायोजितम् अस्योद्घाटनं केन्द्रीय मानव संसाधन विकास मन्त्रिणा स्मृति ईरानिना विहितम् राजधान्यां दिल्ल्यां शासकीय चिकित्सालयानाम् आवासीय चिकित्सकानां साम्प्रतं कार्यावरोधः प्रवर्तते अत्र कार्यरोधान्दोलने केन्द्र शासन नगर निगम दिल्ली शासनाधीन चिकित्सालयानाम् आवासीय चिकित्सकाः सहभागित्वमावहन्ति नौसेनया मुम्बईं निकषा समुद्रे निमग्ना सन्नस्य कामाक्षीति वस्तुवाहि नौपोतस्य समेऽपि विंशतिः चालकदलसदस्याः सुरक्षितं बहिरानीताः सन्ति मुम्बय्यां मलाडक्षेत्रे लक्ष्मीनगर कच्चीबस्तीस्थले विषाक्तमद्यपानात् मृत्युमुपगतानां संख्या एधित्वा शतं संवृत्ता अस्ति असमराज्ये पञ्चजनपदेषु जलाप्लावस्थितिः इदानीमपि चिन्ताकरी दृश्यते एतेषु जनपदेषु आहत्य द्विषष्टिः ग्रामाः जलौघग्रस्ताः प्रायः विंशतिसहस्रं जनाश्च दुष्प्रभाविताः विद्यन्ते भारतीय क्रिकेट दलस्य प्रस्ताविता जुलाई मासीया जिम्बाब्वे देशीया यात्रा सम्प्रति भारतीय क्रिकेट नियामक परिषदा निरस्तीकृता परिषदः टेन स्पोर्ट्स इति प्रणालिकायाश्च मध्ये प्रसारणाधिकार विवादमालक्ष्य यात्रियं निरस्तीकृता अस्ति केन्द्रीय श्रम वृत्तिता राज्यमन्त्री बण्डारू दत्तात्रेयः लखनऊ नगरे राज्यानां श्रम मन्त्रिणां श्रम सचिवानां च क्षेत्रीय सम्मेलने सहभागित्वम् आवहत् अत्रावसरे श्रम मन्त्रिणा निगदितं यत् मेक इन इण्डिया कार्यक्रमं सफलं विधातुं कुशल श्रम शक्तिः अपेक्षिता भविष्यति एतदर्थं च मन्त्रालयः प्रयासनिरतो अस्ति
वार्तासंस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम् By the different departments.